तिष्ठति हृदयं सत्तुष्यानात् तुष्यात्यानं महत् चन्ददगं शिलापस्थलपन्या कोशसन्निभौ दश्यन्ते शिरसं सूक्ष्मं सर्वं प्रतिष्ठितं तस्य मध्ये वह्निशिखा अनियोत्वा संस्थिता नीलतोयरमश्यन्ता विल्यो केशरपाशुरा नीवाराशु गन्तन्वी पीता बाबासदस्तूपमा तस्यां शिखाये मध्ये परमात्मा संस्थिता स ब्रह्मा स शिवः सोमरः परमेश्वरात् तदहं सत्यं परब्रह्मं पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेदं रोवाक्षं स्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् हे परममत्तो उत्साह रक्तशिष्णुस्तवते वीर्याय मृगो न भीमा कुशले कृष्टा यशे त्रिविक्रमणे शशन्ति भुवनानि विश्वाः परो मात्राय सर्वावृता नदे महन्तुवन्ति उपदेदे पृथिव्या विष्णो देवत्तं परमस्य विचक्रमे प्रत्यमेक्षयेतां चक्रमे शैशं महित्वा प्रविष्णुरस्तु दवते वीर्यानस्ताय नाम भवन्तु नो यदो विष्णु चक्रमेः पृथिव्या सप्तधामः तत्त्वष्णो परमं पदं सदा पश्यन्ति सूर्यः दिवेशुरारदन्तः प्रभोषवन्तवो जागृतां सुबन्तेः विष्णो यत्परमं पदं पर्याभ्यनन्तराय सर्वोत्तमं महर्भवति सर्वशन्तये सर्वनेतारि सर्वं जयते हरिः ॐ ॐ हिरण्यवर्णां हरणीं स्वर्णरजतश्रजा चन्द्रां रण्मयीं लक्ष्मीं जातवेतां ममावह तां मावहो जातवेतो लक्ष्मीमरवहामनीः यस्यामरण्यं प्रभूतं कामो दशो स्वामिध्येयं अस्य पूर्वामृतमस्यामस्तिनाथप्रबोधिनी श्रियं देवीं वश्वये श्रीमान् देवी सुक्षदा तां ज्योतिष्मितां रण्यभ्राकारां मात्रां ज्वलन्तीं दुरत्तां दर्पयन्ति भस्मे स्थितां भस्मवर्णां त्यामहुव्ये श्रियं चन्द्रां प्रभासामिषां ज्वलन्तीं श्रियं लोके देवोत्तामधारा तां भस्मनीमीश्वरचरणम् अहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपजोति जातो वनस्पतिस्तव विक्षेत पुल्वः दश्य फलानि तपचा चन्द्रमायाधराय वैदु अलक्ष्मी उवैदुमां देवचिका कीता च मणिनाशः चन्द्रां प्रभासामिषां ज्वलन्तीं शं लोके देवोत्तामधारा तां भक्तनीमीश्वरचरणम् अहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपजोति जातो वनस्पतिस्तव विक्षेत पुल्वः दश्य फलानि तपचा चन्द्रमायाधराय वैदु अलक्ष्मी उवैदुमां देवचिका कीता च मणिनाशः प्रादुर्भूतोत्तराशेष्मिन् कीर्तं मृगं तदाद मे शुद्धिभाषमनां ज्येष्ठामलक्ष्मी नश्यताम्यः अबोधं स्पन्दशर्वां नृत्यते मे ग्रहा गन्धद्वारान्तर्दाक्षं नित्यपुट्टां कर्षिणी ईश्वरीं सर्वभूतानां त्यामहुव्ये श्रिये पद्मनि पद्मास्ते पद्मालिहे पद्मकलाय राक्षे विश्वप्रिये वर्तनो फूले तं पादपद्मं मयि सन्निधत्वा महादेव्यै च विद्महे विष्णुपत्नीश धीमहि तन्नो लक्ष्मी प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नीश धीमहि तन्नो लक्ष्मी प्रचोदयात् भूमिर्मुक्तावृणक्षं मयित्वा वस्ते देव्यग्निमन्तारमन्तदास्ते आयं वाक्पदाङ्गसृष्ट्रिये प्रत्युत्तिवेश्य प्राणानन्दित्यर्त्वा दावर्याशुकल्पमत्रे तत्यो पुनर्यो देव्यामशि यस्तते प्रत्युमते तत्त्वस्य आदित्या विश्वादेवां तत्समापरं मेदिनी देवशुन्तरा देवी वासवी ब्रह्मर्षे पृथ्व्यानं श्रोत्रं शतुर्मना देवी हिरण्यगर्भिणी देवी पुरुषोदरेणो सत्यन्ते सीता समुद्रवती सावित्रणो देवी मह्यङ्की मैत्रणे तट्टे शृङ्गे शृङ्गे यज्ञविभीषणी इन्द्रवग्मी वाग्मी शरषि इगा वायुमती जलशयनी श्रियन्ते राजा सत्यन्तो परिमेतीशो परिदङ्कमायः विष्णुपत्नीं महीं देवीं माधवीं माधवप्रिया लक्ष्मीं प्रियसखीं देवीं नमामक्षतवल्लभा धनुर्धर्मसिद्ध्यै च धीमहि तन्नोदरा प्रचोदयात् धनुर्धराय विद्महे सर्वसिद्ध्यै च धीमहि तन्नोदरा प्रचोदयात् महीं देवीं विष्णुपत्नीं महिर्जां प्रेषामेषाहं अविचार्य जामा त्रेधा विष्णुकालचक्रमे महन्तं पृथ्वीमन्तरिक्षमिच्छवे स्वाइच्छमाना पुण्यगं श्लोकं यजमानस्य गृह्णमति ओं शान्ति शान्ति शान्तिः अर्थ अक्षम योराबरीम्योपामिज्ञायामिज्ञान दैवपते दैवी स्वस्तिरत्नत्तं मानसेभ्यः पूर्वं ददाद्वेषीं चन्नोट्टुब्रवते चतुष्पदे ओं शान्ति शान्ति शान्तिः अहो चक्षाणां दशोदिन सर्ववच्चारशमश्वानां पुष्पयागं करिष्ये राजदत्तं ग्रहेण हरिः सहस्रशीरुषा पुरुषसहस्राक्ष सहस्रभा शभूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्कुलं पुरुष ये वेदकं सर्वं यद्भूतं वक्षभुव्यं उदां पृथत्वशेषानः यदन्नेतादिरोगति ये दावादस्य महिमा अदो जायाय हुच्चपुरुषः पादोश्य विश्वाभूतानि त्रिवात्यात्वं दिवि त्रिवातूर्त्वबुधैत्पुरुषः पादो शेहो भवान् पुनः तदो विश्वं वक्रमा शासन
शनाशनशने अभि तस्मान्तुराडा जायत पुराजोदिपुरुषः स जातोर्जते पश्चात् भूमतो पुरः यत्पुरुषेण हविषाः देवा यज्ञमदन्त्वता वसन्तोऽस्याशीदाञ्जोः ग्रीष्मयुग्मशरद्दवि शब्दायन्यन्परिदयः त्रिशब्दशमितग्रदा देवायत्यज्ञं तन्वानः अपत्यं पुरुषं वक्षु तं यज्ञं परिषत्प्रोच्छन्न पुरुषं जातमस्क्रधा तेन देवा यजन्ता शात्या ऋषयच्चहे तस्मान्त्यज्ञान् सर्वभूतः सम्प्रदं प्रदहाज्यं पशुभुस्तान् कुच्चक्रे वाहिन्या आरण्यात् ग्राम्याक्षहे अद्वयशम्भूतभृक्ते राक्षावसर्मणशमवर्धताधि दश्यतृष्टावदतद्रूपमेति तत्पुरुषस्य विस्समाजानमग्रेः वेदागमेदं पुरुषं महान्तौ आदित्यवर्णं तमस्तवरस्ता तमेवं बुद्ध्वा नमृत इह भवति नान्यबन्धायनाय विद्यते यनायः प्रजापतिश्यर्ति गर्भेऽन्ता अजामनुनो बहुता विजायते। तत्तृष्णा परमं पदं सदा पश्यन्ति सूरिर्वेशुरारदन्तपुरोषन्तो जागदां सन्तः नो यत्परमं पदं पर्याप्यनन्तरा सर्वोत्तमम्